राजा पुरासित् सुरथाभिधानः स्वारोचिषे चैत्रकुलावतंसः मन्वन्तरे सत्यरतो वदान्यः सम्यक् प्रजापालनमात्रनिष्ठः वीरोऽपि दैवात् समरे सकोला विध्वंसिभिः शत्रुबलैर्जितः सन् त्यक्त्वा स्वराज्यं वनमेत्य शान्तं सुमेधसं प्राप मुनिं शरण्यम् तपोवनं निर्भयमावसन् दृच्छायाश्रितः शीतलवातपृक्तः स एकदा राज्यगृहादिचिन्ता पर्याकुलकञ्चितपश्यदार्तं राजा तमूचे सुरतोऽस्मि नाम्ना जितोर्भिर्भ्रष्टविभूतिजालः गृहादिचिन्तामतितान्तरङ्गः कुतोऽसि कस्त्वं वद मां समस्तम् श्रुत्वेति स प्रत्यवदत् समाधी नामास्मि वैश्यो हृतसर्ववित्तः पत्नीसुताद्यैः स्वगृहान्निरस्तः तथापि सोत्कण्ठमिमान् स्मरामि अनेन साकं सुरथो विनीतो मुनिं प्रणम्याह समाधिनामा गृहान्निरस्तोऽपि गृहादिचिन्तां करोति सोत्कण्ठमयं महर्षे ब्रह्मैव सत्यं परमद्वितीयं मिथ्या जगत् सर्वमिदं च जाने तथापि मां बाधत एव राज्य गृहादिचिन्ता वद तस्य हेतुम् ऊचे तपस्वी शृणु भूपमाया सर्वस्य हेतुः सगुणा गुणा सा बन्धं च मोक्षं च करोति सैव सर्वेऽपि मायावशगा भवन्ति ज्ञानं हरेरस्ति विद्धेश्च किन्तु क्वचित् कदाचिन् मिलितौ मितस्तौ विमोहितौ कस्त्वमरेणुकस्त्वमेवं विवादं किल चक्रतु स्म ज्ञानं द्विधैकं त्वपरोक्षमन्यत् परोक्षमप्येतदवेहि राजन् आद्यं महेश्याः कृपया विरक्त्या भक्त्या महत् संगमतश्च लभ्यम् य एतदाप्नोति स सर्वमुक्तो द्वेषश्च रागश्च न तस्य भूप ज्ञानं द्वितीयं खलु शास्त्रवाक्य विचारतो बुद्धिमतैव लभ्यम् क्षमादिहीनो न च शास्त्रवाक्य विचारमात्रेण विमुक्तिमेति देव्याः कटाक्षैर्लभते च भुक्तिं मुक्तिं च सा केवलभक्तिगम्या सम्पूज्यतां साकमनेन दुर्गां कृत्वा प्रसन्नां स्वहितं लभस्व श्रुत्वा मुनेर्वाक्यमुभौ महेशी त्वां पूज्यामास तुरिद्धभक्त्या वर्षद्वयान्ते भवतीं समीक्ष्य स्वप्ने सतोषावपि तावतृप्तौ दृदृक्षया जाग्रति चापि भक्ता वाचेरतुर्द्वौ कठिनव्रतानि वर्षत्रयान्ते सुमुखीं प्रसन्नां त्वां वीक्ष्य तौ तुष्टुवधुः प्रहृष्टौ दैवात् समाधिस्त्ववदनुग्रहेण लब्ध्वा परं ज्ञानमवाप मुक्तिं
भोगाविरक्तः सुरतस्तु शीघ्रं निष्कण्टकं राज्यमवाप भूयः मन्वन्तरे भूपतिरष्टमे स सावर्णिनामा च मनुर्बभूव त्वं भुक्तिकामाय ददासि भोगं मुमुक्षवे संस्मृतिमोचनं च किञ्चिन्न पृच्छामि परं विमूढो नमामि ते पादसरोजयुग्मम्।